येनाक्षरसमाम्ना यमधिगम्य महेश्वरात् कृत्स्नं व्याकरणं प्रोक्तं तस्मै पाणिनिनमः येन धौता गिरः पुंसां विमलैः शब्दवारिभिः तमश्चानजं भिन्नं तस्मै पाणिनये नमः वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं चातोऽस्मि मुनित्रयम् अथ शब्दानुशासनम् अथ माहेश्वराणि सूत्राणि आ इ उन लिक ए ओंग ऐ औच हयवरट लण यमगणनम जभई खडदश आ जबगडदश खपई सत्सर्हन इति माहेश्वराणि सूत्राणि अथ अष्टाध्यायी सूत्र पाठः षष्टोऽध्यायः प्रथमः पादः कल्याणी आम महोदय क्षयो निवासे तदेव किल क्षयो निवासे जयकरणम् वृषादीनाञ्च संज्ञायामुपमानम् निष्ठा च द्व्यजनात् शुष्कधृष्टौ आशितः कर्ता रिक्ते विभाषा जुष्टार्पिते च छन्दसि नित्यं मन्त्रे युष्मदस्मदोर्ङसि नैच यतो नावः ईडवन्दवृषंसदुहान्यतः ईडवन्दवृषंसदुहाम्यतः विभाषावेण्विन्धानयोः त्यागरागहासकुहश्वठक्रथानाम् उपोत्तमं रीति चन्यन्यतरस्याम् मतोः पूर्वमात् संज्ञायां स्त्रियाम् अन्तोवत्याः ईवत्याः चौ चौ समासस्य एकाचश्चायोल्यपि च ये च क्षय्यजय्यावकस्सवर्णे ये च क्षय्यजय्यावकस्सवर्णे अवपथा हिंसायामनुदात्तस्य विभाषा क्षय ईवत्या स्त्रीणि
avapatha himsaya manudattasya vibhasha kshaya ivatya strini avapatha himsaya anudattasya vibhasha kshaya ivatya strini. Uttamam. Dhanyavadaha. Dhanyavadaha.